नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। मालिन्यसंस्करणम् अस्मिन् वर्षे एप्रिल् मासस्य प्रथमदिनादारभ्य चतुर्विधरूपेण कर्तुं निश्चिताय केन्द्रसर्वकारस्य नूतननियमनिर्णयपश्चात्तले एव एषः निर्णयः। बृहत् प्रासादानां स्वामिनः बृहत् मालिन्य उत्पादकाः बल्क् वेस्ट् जनरेटर इति विभागे आगच्छेयुः। जनप्रतिनिधयः अपि मालिन्य संस्करणस्य नियमपरे उत्तरवादित्वे आगच्छेयुः। मालिन्य निष्कासनं संस्करणं च निरीक्षितुं राज्ये एकीकृत संविधानम् आरभेत। अस्याः पद्धत्याः एकोपनार्थं मुख्यसचिवः, जिल्ला प्रशासकः, तद्देशस्थापनस्य समितिः च रूपीकरिष्यति। एषः निर्णयः समस्तराज्येषु केन्द्रशासनप्रदेशेषु च पालनीयमिति सर्वोच्चन्यायालयस्य आदेशः च अस्ति। शतोपरि जनानां सान्निध्ये कृतसमारोहेषु 3 दिनात् पूर्वमेव तद्देशस्वयंभरणस्थापनेषु निवेदनीयं। मालिन्यानि चतुर्विधरूपेण करणीयानि च। राज्ये अस्मिन् ऋतौ अत्युष्णं पालक्काड् जिल्लायां रेखाङ्कितमस्ति। 49.8 डिग्री तापनिला एव पालक्काड् समाजे निर्णीता अस्ति। अस्याः पश्चात् पुनलूर्देशे 38 डिग्री, कोट्टयं समाजे 37.3 डिग्री च रेखाङ्किते स्तः। मार्च् मासस्य 31 दिनं यावत् अस्मात् परम् उष्णाधिक्यं न भविष्यतीति मन्यते। येषु दिनेषु सर्वेषु मण्डलेषु सतडिद्विद्युतवर्षाः समानि निधानकालीनवर्षाः च आगच्छेयुः इति पर्यवेक्षकसङ्घः प्रास्तौत्। धन्यवादः।